कृष्णं वन्दे जगद्गुरुम्। ॐ यज्ञसङ्कल्पः। ॐ श्रीमद्भगवतः परमपुरुषस्य पारमैश्वर्यादियोगपरिपूर्णस्य श्रीमहेन्द्रस्याज्ञया पर्वतमानस्य आद्यब्राह्मणो द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमे पादे जम्बूद्वीपे भरतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः दक्षिणे तीरे शालिवाहनशके सिद्धेश्वरमण्डले अगस्त्यक्षेत्रे आन्ध्रदेशे शेषाचलपर्वतपान्ते श्रीमहेन्द्रदेवता सन्निधौ श्रीघुटिकसिद्धेश्वर इष्टकामेश्वरी देवता सन्निधौ त्रिमुखी दुर्गा पंचमुखी दुर्गा भैरव महादेवता सन्निधौ सीता लक्ष्मण आंजनेय समेत श्रीरामचंद्रमूर्ति देवता सन्निधौ उमा सांब सदाशिव देवता सन्निधौ क्षेत्रपालक ग्रामदेवता सन्निधौ मम प्रियगुरु सद्गुरु बाला त्रिपुर सुंदरी महंत श्री जगदीशगिरी महाराज भगवान सद्गुरु पोलय्या भगवन् महर्षि रमण काव्यकंठ वासिष्ठ श्री गणपति मुनि ब्रह्मर्षि दैवरात वैश्वामित्र श्री गुरु दत्तात्रेय महर्षि देवता सन्निधौ सप्तर्षि देवता सन्निधौ श्री वासिष्ठ वैदिक तपोवन पीठायां श्री गायत्री तपोवन पीठांतर्गत यावत् सिद्धपुरुषदेवता सन्निधौ गोमाता वृषभदेवता सन्निधौ अस्मिन् वर्तमानकालव्यावहारिकचान्द्रमाणेन श्री विश्वावसु नाम संवत्सरे दक्षिणायने वर्ष ऋतौ श्रावणमासे कृष्णपक्षे अष्टम्यां शुभतिथौ वासरः श्रीकृष्णाष्टमी पर्वदिनमहोत्सवसमये अस्माकम् आङ्गिरससैन्यकार्यत्रयार्षेय सुगोत्रोद्भवस्य श्रीसूर्यफणिमाधवशरमनामधेयस्य धर्मपत्नी राजराजेश्वरी नामदेवती सकुटुम्बस्य सबान्धवस्य गार्गे सुगोत्रोद्भवस्य लोकेशप्रणवदत्ता नामधेयस्य सकुटुम्बस्य गार्गे सुगोत्रोद्भवती कुमारी अदिति नामदेवती सकुटुम्बस्य सबान्धवस्य मम मातृश्री गार्गे सुगोत्रोद्भवती सावित्री नामदेवती सकुटुम्बस्य सबान्धवस्य मम गोसन्तत्यानां नागेश्वरगोत्रोद्भवस्य रोशन सेनापति नामधेयस्य धर्मपत्नी साई विशाला ज्योति नामदेवती सकुटुम्बस्य सबान्धवस्य मुनगलगोत्रोद्भवस्य नागराजुल नायडु नामधेयस्य धर्मपत्नी पंकजन नामदेवती सकुटुम्बस्य मुनगलगोत्रोद्भवस्य जयप्रकाश नामधेयस्य सकुटुम्बस्य सबान्धवस्य चेन्नेल्लुगोत्रोद्भवस्य श्रीनाथ नामधेयस्य धर्मपत्नी स्मिता नामदेवती सपुत्रकस्य चेतन् नामधेयस्य सकुटुम्बस्य सबान्धवस्य हरिदसगोत्रोद्भवस्य वेङ्कटलक्ष्मी नृसिंहमूर्ति नामधेयस्य धर्मपत्नी जयलक्ष्मी नामदेवती सपुत्रिकस्य साई दुर्गाञ्जलि नामदेवती सकुटुम्बस्य सबान्धवस्य कौण्डिन्यसगोत्रोद्भवस्य चन्द्रशेखर नामधेयस्य धर्मपत्नी माधवी नामदेवती सकुटुम्बस्य सपुत्रिका चिन्मयी नामदेवती अखिल नामधेयस्य सकुटुम्बस्य सबान्धवस्य कौण्डिन्य महामुनिगोत्रोद्भवस्य सतीश कुमार नामधेयस्य धर्मपत्नी ललिता कुमारी नामदेवती सपुत्रिकस्य काव्या नामधेयस्य संजय नामधेयस्य हरितसगोत्रोद्भवस्य सुब्रह्मण्य वेङ्कटेश नामधेयस्य हरितसगोत्रोद्भवस्य विष्णु नामधेयस्य सकुटुम्बस्य सबान्धवस्य भरद्वाजसगोत्रोद्भवस्य रविशङ्कर् सन्तोष शर्मा नामधेयस्य धर्मपत्नी पूर्णिमा नामदेवती सकुटुम्बस्य कुशाल नामधेयस्य भरद्वाज नामधेयस्य सकुटुम्बस्य सिरिनीलगोत्रोद्भवस्य महेश बाबू नामधेयस्य सकुटुम्बस्य उत्तमुलगोत्रोद्भवस्य हरिकृष्णकान्त नामधेयस्य सकुटुम्बस्य पराशरगोत्रोद्भवस्य विश्वनाथन् नामधेयस्य धर्मपत्नी रमा नामदेवती सकुटुम्बस्य पराशरगोत्रोद्भवस्य सूर्यतेजा नामधेयस्य पराशरगोत्रोद्भवती काव्यश्रीरत्ना नामदेवती सकुटुम्बस्य सबान्धवस्य कौशिकसगोत्रोद्भवस्य चंद्रमौली शर्मा नामधेयस्य धर्मपत्नी अनंतलक्ष्मी नामदेवती। रामकृष्ण कौशिकसगोत्रोद्भवस्य रामकृष्ण नामधेयस्य धर्मपत्नी नीलवेणी नामदेवती सकुटुम्बस्य स्वबान्धवस्य श्रीवस्तवगोत्रोद्भवस्य रामानुजन् नामधेयस्य धर्मपत्नी पद्मा नामदेवती श्रीनिवास राघव नामधेयस्य सकुटुम्बस्य स्वबान्धवस्य वसुधर्म ब्रह्मर्षि गोत्रोद्भवस्य नारायणराव नामधेयस्य श्रीनिवासराव नामधेयस्य जयश्री नामदेवती यश्मिता नामदेवती रोषिता नामदेवती सकुटुम्बस्य स्वबान्धवस्य श्रीवत्ससगोत्रोद्भवस्य वेङ्कटनागश्राव्या नामधेवती तुषारा नामदेवती जयती नामदेवती सकुटुम्बस्य सबान्धवस्य उपमन्युगोत्रोद्भवस्य मयाङ्क अवस्थी नामधेयस्य धर्मपत्नी मधुलिका नामदेवती सन्तिष्ठा नामदेवती श्रीराम अवस्थी नामधेयस्य सकुटुम्बस्य वत्ससगोत्रोद्भवस्य राकेश जोशी नामधेयस्य धर्मपत्नी स्वाति द्विवेदी नामधेवती सकुटुम्बस्य वत्ससगोत्रोद्भवती भारती जोशी नामधेवती ख्याति जोशी नामधेवती सकुटुम्बस्य सबान्धवस्य मधवोनिगोत्रोद्भवस्य नरसिंहुलु नामधेयस्य मधवोनिगोत्रोद्भवस्य राजा रवीन्द्र नामधेयस्य सकुटुम्बस्य सबान्धवस्य मुम्मनमोनिगोत्रोद्भवस्य शेखर नामधेयस्य धर्मपत्नी तेजालक्ष्मी नामदेवती मोक्षभैरवा नामधेयस्य मोक्षवाराही नामदेवती सकुटुम्बस्य सबान्धवस्य वस्त्रकुलगोत्रोद्भवस्य शिवनाग श्रीनिवास नामधेयस्य धर्मपत्नी क्रान्ति सिन्धु नामदेवती तेजो वैष्णवी नामधेवती गुरुराज गणेश नामधेयस्य सकुटुम्बस्य सबान्धवस्य मुरिपालगोत्रोद्भवस्य मुरलीधर नामधेयस्य धर्मपत्नी मीनाकुमारी नामधेवती मुरिपालगोत्रोद्भवस्य पार्थसारथी नामधेयस्य सकुटुम्बस्य सबान्धवस्य मल्लपूलगोत्रोद्भवस्य सुब्बय्या नामधेयस्य धर्मपत्नी समेतस्य शिवकुमारी नामदेवती सकुटुम्बस्य सबान्धवस्य कश्यपगोत्रोद्भवस्य रामलिङ्गाचार्युलु नामधेयस्य धर्मपत्नी वेङ्कटकलावती पद्मजा नामदेवती सकुटुम्बस्य सबान्धवस्य సకుటుంబస్య సబాంధవస్య అందరూ చక్కగా మమ అస్మాకం సహకుటుంబానాం సపరివారాణాం సరాష్ట్రీయాణాం సర్వేషాం జనానాం క్షేమస్థైర్య శుభభయాయుష్యారోగ్య ఐశ్వర్యానందాది యోగ్యతా సిద్ధ్యర్థం గో భూ ధన ధాన్యాది సకల సంపత్త్యభ్యుదయార్థం అభీష్ట మనోవాంఛా ఫల సిద్ధ్యర్థం భగవాన్ ఇంద్రదేవత సంపూర్ణ కృపా కటాక్ష రక్ష అనుగ్రహ ప్రసాద సిద్ధి ద్వారా శత్రుబాధానాం యాతుధాన బాధానాం విద్వేష బాధానాం విరోధి బాధానాం దుష్టశక్తి బాధానాం నివారణార్థం యజ్ఞపురుష అనుగ్రహ ప్రసాద సిద్ధి ద్వారా ఇంద్ర దశమహావిద్యాది దేవత అనుగ్రహ ప్రసాద సిద్ధి ద్వారా వృత్తి వ్యాపార ఉద్యోగ విద్య అభివృద్ధి సిద్ధ్యర్థం ఉన్నత అవకాశ ప్రాప్త్యర్థం సకల జన ఆనుకూల్యతా సిద్ధ్యర్థం యజమానే జాతకరీత్యా గ్రహ నక్షత్ర దశ వశాత్తు సంభవిత సమస్త దోష పరిహారార్థం భగవాన్ ఇంద్రదేవతా సంపూర్ణ కృపా కటాక్ష సిద్ధి ద్వారా అభ్యుదయ ఆనంద ప్రాప్త్యర్థం సత్వశుద్ధి ద్వారా అమృతత్వ సిద్ధ్యర్థం మమ మాతృదేశ భారతదేశ సంపూర్ణ సంరక్షణ ప్రాప్త్యర్థం భారత భూభాగ స్థిత అంతర్బాహ్య శత్రు సంహార ప్రాప్త్యర్థం ఇంద్ర దశమహావిద్య యజ్ఞమహం కరిష్యే. ఓం అగ్నిం దూతం పురోదతే ఇతి విరూపాంగిరస ఋషి అగ్నిర్దేవత గాయత్రీ ఛందః అగ్నిర్దేవత గాయత్రీ ఛందః అగ్ని ప్రతిష్టాపనే వినియోగః. ఓం అగ్నిం దూతం పురోదదే హవ్యవాహముపబ్రువే దేవాం ఆసాదయాదిహ. ఓం అగ్నిం దూతం పురోదదే. हव्यवाहमुपब्रुवे देवान् आसादयादिह। ॐ अग्निं दूतं पुरोददे हव्यवाहमुपब्रुवे देवान् आसादयादिह। ॐ भूर्भुवस्वः अग्निं प्रतिष्ठापयामि। ॐ जुष्टोदमूना इति वसुश्रुताद्रे ऋषि अग्निर्देवता इति राहुगणो गौतमहर्षिः अग्निर्देवता दृष्टुप्छन्दः अग्न्यावाहने प्रार्थने च विनियोगः। ॐ ॐ भूर्भुवस्वः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। सवित्रे इदं नमः। अग्निमीळे इति मधुश्चन्दा विश्वामित्रहर्षिः अग्निर्देवता गायत्री छन्दः पूर्वाङ्गहवने विनियोगः। ॐ अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातामं स्वाहा। अग्नय इदं नमः। इषेत्वोर्जेत्वा इति काण्डर्षिः कूर्कच देवता यजुश्छन्दः पूर्वाङ्गहवने विनियोगः। ॐ इषेत्वोर्जेत्वा स्वाहा। इषे ऊर्जे च इदं नमः। अग्न आयाहीति भरद्वाजो भार्गव अग्न आयाही इति अग्न आयाहीति भरद्वाजो भार्गस्पत्य ऋषि अग्निर्देवता गायत्री छन्दः पूर्वाङ्गहवने विनियोगः। ॐ अग्न आयाहि वीतये घृणानो हव्यदातये निहोता सत्स्य बर्हिष स्वाहा। अग्नय इदं नमः। शं नो देवीरभीष्टया इति आम्बरीष सिन्धुद्वीपर्षिः आपो देवता गायत्री छन्दः पूर्वाङ्गहवने विनियोगः। ॐ ॐ ॐ शं नो देवीरभीष्टया आपो भवन्तु पीतये संयोरभिश्रवन्तु नः स्वाहा। अद्भय इदं नमः। गणानां त्वा इति सौनको भार्गवः कृत्स्नमहर्षिः ब्रह्मणस्पतिर्बृहस्पतिर्देवता जगतीच्छन्दः पूर्वाङ्गहवने विनियोगः। ॐ ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनं स्वाहा। ब्रह्मणस्पत इदं नमः। ॐ तत्ते सवितस्तुरीयम् इति दैवरात वैश्वामित्र ऋषिः सविता देवता गायत्री छन्दः पूर्वाङ्गहवने विनियोगः। ॐ तत्ते सवितस्तुरीयं पदं पश्यामि दर्शितं ज्योतिर्विश्वस्य दर्शयत् स्वाहा। सवित्रे इदं नमः। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। ॐ वनेम पूर्वैरर्यो मनीषाग्निः सुशोको विश्वान्यस्याघ स्वाहा। अग्नयैदं नमः। ॐ वनेम पूर्वैरर्यो मनीषाग्निः सुशोको विश्वान्यस्याघ स्वाहा। अग्नयैदं नमः। वनेम पूर्वैरर्यो मनीषाग्निः सुशोको विश्वान्यस्याघ स्वाहा। अग्नयैदं नमः। प्रथमा काली और्वप्रा इति कुशिकः सौभरो रात्रिर्वा भारद्वाजी रुचिः रात्रिदेवता गायत्री छन्दः यज्ञे ब्रह्माग्नेया प्रधान आज्या हविर् श्वेतसस्परि लवंग कृष्णजल अमृतवल्ली सहित प्रधान यज्ञे विनियोगः। ॐ और्वप्र अमर्त्यानिवतो देव्यो उद्वतः ज्योतिषा बाधते तमघ स्वाहा। रात्रीदं नमः। पृथिव्यै इदं नमः। ॐ वर्षन्तु ते विभावरि दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मद्विषो जघि स्वाहा। पृथिव्यै इदं नमः। ॐ गौरीर्मिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवशी सहस्राक्षरा परमे व्योमन् स्वाहा। विश्वे देवाय इदं नमः। ॐ गौर्धयति मरुतां श्रवस्युर्माता मघोनां युक्तावग्निरथानां स्वाहा। ॐ अयं शशिङ्गे येन गौरभिं व्रतामिमातिमायुं ध्वसनावधिश्रिता सा चित्तिभिर्निहिचकारमत्यं विद्युद्भवन्ती प्रतिवव्रिमौ गतः स्वाहा। विश्वे देवाय इदं नमः। ॐ अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजन अदितिर्जातमदितिर्जनित्वं स्वाहा। विश्वे देवाय इदं नमः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदाः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः स्वाहा। जातवेदसे अग्नय इदं नमः। ॐ ॐ संहोत्रं स्म पुरा नारी समनं वावगच्छति वेधाहृतस्य वीरिणीन्द्रपत्नी महीयते विश्वस्मादिन्द्र उत्तरः स्वाहा। इन्द्राय इदं नमः। ॐ इहेन्द्राणीमुपक्वये वरुणानीं स्वस्तये अग्नायीं सोमपीतये स्वाहा। इन्द्राणि वरुणानि अग्नायः इदं नमः। ॐ मोषुणः परापरा निर्ऋतिर्दुर्हणावधीत् पदीष्टतृष्णया सह स्वाहा। मरुतः इदं नमः। ॐ तदिदास भुवनेषु ज्येष्ठं यतो जज्ञ उग्रस्त्वेषं नृम्णः सद्यो जज्ञानो निरिणादि शत्रूननूयं विश्वे मदन्त्यूमाघ स्वाहा। इन्द्राय इदं नमः। ॐ महो अण्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति स्वाहा। सरस्वत्यै इदं नमः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा। सवित्रे इदं नमः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावघ स्वाहा। जातवेदसे अग्नये इदं नमः। ॐ महालक्ष्मी। ॐ यस्य प्रयतो भूत्वा जुहुयादाज्यमङ्गहं श्रियपञ्चदशश्चञ्च श्रीकामस्तततं जपेत् स्वाहा। महालक्ष्मी इदं नमः। ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनं स्वाहा। ब्रह्मणस्पद इदं नमः। ब्रह्मणस्पदे त्वमस्य यन्ता सूक्तस्य बोधितनयं च जिन्वा विश्वं तद्भद्रं यदवन्ति देवा बृहद्वदेम विधते सुवीराः स्वाहा। ब्रह्मणस्पदे इदं नमः। ॐ सचीव इन्द्रपुरुकृद्युमत्तमतवेदितमभितश्चेकिते वसु अतः सङ्गृभ्याभिभूत आभरमात्वा यतो जरितुः काममूनयीह स्वाहा। इन्द्राय इदं नमः। भगवान् इन्द्राय नमो नमः। ॐ द्रखं जिगां सन्ध्वरसमनिन्द्रां ते तिक्ते तिग्मातुजसे अनीका ऋणाचिद्यत्र ऋणयान उग्रो दूरे अज्ञाता उषसो बबाधे स्वाहा। इन्द्राय इदं नमः। ॐ तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः स्वाहा। दुर्गायै इदं नमः। ॐ धामन्ते विश्वं भुवनमधिश्रितमन्धः समुद्रे हृद्या अन्तरायुषि अपामनीके समिधेय आभृतस्तमस्यामा मधुमन्तं त ऊर्मिं स्वाहा। अग्नय इदं नमः। ॐ विज्योतिषा इति संस्रावहवने विनियोगः। कुमारात्रे ऋषग्निर्देवता त्रिष्टुप्छन्दः संस्रावहवने विनियोगः। ॐ विज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणिते मघित्वा देवीर्मायाः सगते दुरेवाघः सिसीते शृङ्गे रक्षसे विनिक्षे स्वाहा। देवा యజ్ఞేశ్వర అగ్నయ ఇదం నమః. అందరూ చక్కగా ఈ పడే బిందువును చూసి మీ మనసులో ఉన్న కామ్యాన్ని కోరుకోండి యజ్ఞేశ్వరుణ్ణి. ఈ పడే బిందువు శత్రువుల నుంచి, ఆపదల నుంచి, సంకటముల నుంచి మనల్ని రక్షించేటువంటి శక్తిదాయకమైనటువంటి బిందువు. ఎందుకని ఇది సంస్రాభవనం, చివరిలో పడేటువంటి విశ్వే దేవతాత్మకమైనటువంటి శక్తి. యజ్ఞేశ్వరుడు మన యొక్క సమస్త కామ్యములను నెరవేర్చుగాక. మనకు మన కుటుంబానికి సంపూర్ణ కవచమై మనల్ని కూడా సంరక్షించుగాక. ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. యజ్ఞేశ్వర భగవానికి జై. సవితా పశ్చాత్తాత్ ఇదిలు శోధానకహర్షిః సవితా దేవతా త్రిష్టుప్ఛందః పూర్ణపాత్ర జలసేచనే చతుర్దిక్షుః పూర్ణపాత్ర జలసేచనే వినియోగః. విశ్వమందంతటా వ్యాపించినటువంటి సావిత్రి దేవతాత్మకమైనటువంటి శక్తి, ప్రకృతి పరదేవత, అన్ని వైపుల నుండి కూడా మనల్ని రక్షించేటువంటి మహామంత్రము. ఓం సవితా పశ్చాత్తాత్ సవితా పురస్తాత్ సవితోత్తరాత్తాత్ సవితాధరాత్తాత్. सविता नः सुवतः सर्वतातिं सविता नो रासतां दीर्घमायुः। ॐ सविता पश्चात्तातु सविता पुरस्तातु सवितोत्तरात्तातु सवितानरात्तातु सविता नः सुवतः सर्वतातिं सविता नो रासतां दीर्घमायुः। ॐ आपो अस्मान् इति देवस्रवाः ऋषिः। आपो देवता दृष्टुप् छन्दः। पूर्णपात्रजले मार्जने विनियोगः। సరిగ్గా కూర్చో। ఓం ఓం आपो अस्मान् मातरः सुन्धयन्तु घृतेन नो घृतवः पुनन्तु विश्वं हिरिप्रं प्रवहन्ति देवीरुदिदाभ्यः शुचिरापूतयेमि। ॐ आपो अस्मान् मातरः सुन्धयन्तु घृतेन नो घृतवः पुनन्तु विश्वं गिरिप्रं प्रवहन्ति देवीरुदिदाभ्यः शुचिरापूतयेमि। ॐ ॐ इदमापप्रवगत यत्किञ्च दुरितं मयि यद्वाहममिदुद्रोह यद्वा सेप उदानृतम् आपो अध्यान्वजारिषं रसेनासमगस्महि पयस्वान् अग्न आगाहीतं मा संसृजवच्छसा। ఈ నీళ్ళు పట్టుకో। ఓం ఇదమాపప్రవగత యత్కించ దురితం మయి యద్వాహమమిదుద్రోహ యద్వాసేప ఉతానృతం आपो अध्यान्वचारिषं रसेना समगस्महि पयस्वान् अग्न आगाहीतं मा సంసృజవర్చసా। ఈ యజ్ఞానికి గోత్రనామాలు ఇచ్చిన మీ అందరికీ కూడా చతుర్దిక్షు అన్ని దిక్కుల వైపును ఈ మంత్రజలం మార్జనం చేయబడింది. ఈ మంత్రతీర్థం మీకు లభించినట్లుగా మీరు విశ్వసించాలి. ఈ దేవతలు విశ్వవ్యాప్తమైనటువంటి శక్తులు, ఒక చోట ఉన్నటువంటి వాళ్ళు కాదు. ఇప్పుడు ఇక్కడ ఈ క్షణం చదివినటువంటి ఈ మంత్రపఠనం మీకు కూడా ఈ యజ్ఞఫలాన్ని ప్రసాదిస్తుంది. మీ అందరి మీద కూడా ఈ మంత్రంతో ఇప్పుడు మీరు చేసినటువంటి పాపాలు కానీ, మీరు చేసి పలికినటువంటి దుష్టవాక్కులు కానీ, శాపనార్థాలు కానీ ఇట్లాంటివన్నీ కూడా పోయి మీ అందరూ కూడా ఈ యజ్ఞపు తీర్థంతో పునీతులవ్వాలనేటువంటి మంత్రం ఇది. ఇదమాపప్రవగత యత్కించ దురితం మయి యద్వాహమవిదుద్రోహ యద్వాసేప ఉతానృతం आपो अध्यान्वचारिषं रसेन समगस्महि पयस्वान् अग्न आगहि तं मा संसृजवर्चसा। ఓం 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 त्वमग्ने प्रयत दक्षिणं नरं वर्मेव स्यूतं परिपासि विश्वतः स्वाधुक्षद्मायो वसतौ स्यो न कृज्जीवयाजं यजते सोपमातिवाः। ॐ जातवेदसे इति मारीचः कश्यपो ऋषिः। जातवेदाग्निः देवता त्रिष्टुप् छन्दः। प्रदक्षिणावर्तने विनियोगः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदाः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः। ॐ अग्नेन यसुपथा इति मैत्रावरुणिरगस्त्य ऋषिः। अग्निर्देवतां त्रिष्टुप् छन्दः। प्रदक्षिणावर्तने विनियोगः। ॐ अग्नेन यसुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् योऽध्यास्मज्जुहुराणमेनो भूयिष्ठान् ते नम उक्तिं विधेम। యజ్ఞేశ్వరాయ నమః। అగ్నేశ్వరుడి చుట్టూ ప్రదక్షిణం చేస్తే ముల్లోకాలు ప్రదక్షిణం చేసినట్టే. జాతవేదసుడు సర్వత్రా వ్యాపించి ఉన్నటువంటి వాడు. ఏంటి? వైద్యుతాగ్ని, పార్థివాగ్ని, హవనీయాగ్ని, జీవాగ్ని అంతటా వ్యాపించినటువంటి యజ్ఞేశ్వరుడికి ప్రదక్షిణం చేయడం అంటే సకల దేవీ దేవతలకు. బ్రహ్మాండానికే ప్రదక్షిణం చేసినట్లు అదనమాట. యజ్ఞేశ్వర పాహిమాం పాహిమాం పాహిమాం. ఆసనం తీసుకురా. బ్రాహ్మణే దక్షిణాదానం. ఈ యజ్ఞానికి యజ్ఞదక్షిణ సమర్పించినటువంటి వాళ్ళందరికీ, అందరూ కూడా సమర్పించినటువంటి దక్షిణ ఇప్పుడు ఈ యజ్ఞానికి ఆధ్వర్యాన్ని వహించి యజ్ఞ కార్య నిర్వహణ భారాన్ని వహించినటువంటి ఇంద్రస్వరూపమైన బ్రహ్మణస్పతికి, బ్రహ్మణస్పతి స్వరూపమైన ఇంద్రునకు, సద్గురు దేవతా మూర్తులకు కూడా ఈ దక్షిణ ఇప్పుడు మనం సమర్పిస్తున్నాం. ఇది యజ్ఞ దక్షిణ. దక్షిణ చేత యజ్ఞం సఫలీకృతం అవుతుంది. దక్షిణ చేతనే మనిషి దక్షత కలిగిన వాడు అవుతాడు. దక్షిణ మనం లోభత్వానికి కానీ, ఈర్ష్య అసూయలకి కానీ, అలాగే వెలితి ఉండకూడదు. న్యూనాయిత్వ భావం లేకుండా, మనకున్నది అప్పు చేయకుండా, మనకున్నది మనం శక్తి ప్రకారంగా మనం ఎప్పుడైతే దక్షిణగా సమర్పిస్తామో ఆ దక్షిణ సాక్షాత్తు యజ్ఞేశ్వరుడికి సమర్పించినటువంటి దక్షిణ అయి మనల్ని పరీక్షిస్తాడు స్వామి. మనం ఇచ్చేటప్పుడు ఏ బుద్ధితో ఇస్తున్నామనేది. కాబట్టి ఇచ్చేది రూపాయి అయినా సరే సాత్వికమైన ఉన్నతమైన భావంతో, సద్భావనతో మనం దక్షిణ ఇవ్వాలి. అంతేగాని నేను ఇచ్చాను కదా చూడు అని చెప్పని చూపించుకోవడానికి కాదు, 10 మందికి చెప్పుకోవడానికి కాదు. దక్షిణ ఇచ్చేది ఎందుకు మనం? దక్షత పేరులోనే ఉంది. రెండు దక్షిణ. దక్షిణ అంటే ఏంటి? మనకి గణపతి ముని గారు దాని అర్థం కూడా చెప్పారు. ఇప్పుడు ఏంటంటే మనల్ని మనం లోపల ఉన్నటువంటి అంతర్యామి అయిన స్వామికి సమర్పించుకోవడం, అది దీంతోనే ప్రారంభం అవుతుంది. కాబట్టి ఈ మంత్రంలో ఏమని చెప్తున్నారు ఇక్కడ? కొంతమంది దక్షిణగా పూర్వకాలంలో గోవులను ఇచ్చేవాళ్ళు, దక్షిణగా అశ్వములను ఇచ్చేవాళ్ళు, దక్షిణగా వెండినిచ్చేవాళ్ళు, దక్షిణగా బంగారాన్ని ఇచ్చేవాళ్ళు, భూమిని ఇచ్చేవాళ్ళు, దక్షిణగా ఇలాగ వెలితి భావన లేకుండా ఎవరైతే ఉన్నతమైనటువంటి భావనతో దక్షిణ ఇస్తున్నారో వారందరికీ సమృద్ధికరమైనటువంటి అన్నము లభించుగాక, వారందరికీ కూడా యజ్ఞ ఫలము దక్కుగాక, వారందరూ అన్ని కార్యములలోనూ విజయము చెందుగాక, వారికి దేవతా సఖ్యత్వము ప్రాప్తించుగాక. ఇది ఒక సూక్తమే ఉంది, దక్షిణా సూక్తం ఋగ్వేదంలో. అందులోంచి ఒక మంత్రాన్ని గణపతి ముని గారు మనకు ప్రతిపాదించినటువంటి మంత్రంతో ఇప్పుడు మనకి ఎంతో అద్భుతంగా ఈ యజ్ఞ ఆనుకూల్యతనిచ్చినటువంటి ఇంద్ర బ్రహ్మణస్పతులకు, మన సద్గురు దేవతామూర్తులకు మనం చేసే ప్రతీదీ గురుదక్షిణగా స్వీకరించు స్వామి అని మా భుక్తిని, మా ముక్తిని, మా సమస్తాన్ని కూడా మాకు ప్రసాదించేటువంటి వాడవు, మా జీవనాన్ని మాకు ఇచ్చేటువంటి వాడవైనా నీకు మమ్ము మేము అంకితం చేసుకుంటున్నాము. మేము చేసే ప్రతీదీ గురుదక్షిణగా చెప్పుకోగలిగేంత విధంగా మేము ప్రవర్తింతుముగాక. ఇది దక్షిణ. అలా మనం గురుసేవ చేయాలి, అది గురుదక్షిణ అని చెప్తూ ఇప్పుడు దక్షిణ సమర్పించి దక్షిణాస్వం గితి దివ్యాంగిరస ఋషి దక్షిణా దేవతా జగతి ఛందః దక్షిణా ప్రదానే వినియోగ. ఓం దక్షిణాస్వం దక్షిణాగాం దదాతి దక్షిణా చంద్రముదయద్ధిరణ్యం దక్షిణాన్నం వనుతే యో న ఆత్మా దక్షిణం వర్మ కృణితే విజానన్. అమ్మలు బంగారు తల్లు బొంగో తల్లు దా రాజేశ్వరి దా పెట్టు. అంతే దా ప్రదక్షిణ చేద్దాం. అమ్మలు అమ్మలు ఆగు ఆగు అది కొట్టలే అటు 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 ఇదమ్మా నేను పట్టుకుంటాను. అది మొత్తం తినలేదురా నాయన. ఏ మనుషులు ఏం లోపం. రా రాజేశ్వరి రా, ఇంకా కొండది ఇది. ఆగావో ఆత్మన్నుతభద్రమక్రం సీదంత్రేరణయన్ త్వస్మే ప్రజాపతిః పురురూపా ఇహ స్యురింద్రాయ పూర్వేరుషు సోదుహానాः ఇంద్రో యజ్వనే ప్రణతే చ శిక్షత్యుపేత్య దధాతి న స్వం ముషాయతి భూయో భూయో రయమిదస్య వర్ధయన్నభిన్నే కిల్యేన దదాతి దేవయుం. రండి. గావో భగో గావ ఇంద్రో మే అచ్చాన్ గావః సోమస్య ప్రథమస్య భక్షః ఇమాయా గావః స జనాస ఇంద్ర ఇచ్చామి దృఢా మనసా చిదింద్రం. అమ్మ రావణమ్మ. यूयं गावो मेधयता कृतं चिदश्रीरं सुप्रतीकं भद्रं गृहं कृणुत भद्रवाचो बृहद्वो वय ఉచ్యతే సభాసు. మా గోమాత యజ్ఞఫలాన్ని అనుగ్రహింతువుగాక.